ओम श्री गुरुभ्यो नमः। अग्रिम कार्यक्रमः अस्ति प्रथमस्य चलनचित्रस्य ऑडिशन। एषा हास्यनाटिका अस्ति। ऑडिशन योजनानुसारेण प्रचलति वा न वा, निर्देशिका यथा इच्छति तथा अभिनेतृं प्राप्नोति वा न वा, पश्याम अग्रिमायां नाटिकायां। पहला फिल्म का ऑडिशन, ये है अगला कार्यक्रम। क्या ये ऑडिशन योजना के अनुसार होता है या नहीं होता? क्या निर्देशिका को अपना चुना हुआ अभिनेतागण मिलता है या नहीं मिलता? तो आइए देखते हैं इस अगली नाटिका में। निर्देशिका अस्मि। अद्य मम प्रथमस्य चलनचित्रस्य ऑडिशन अस्ति। अहं बहु संतुष्टा अस्मि। अभिनेताराः इदानीं न आगतवन्तः। सहायके अत्र आगच्छतु। बहिः बहवः जनाः सन्ति, ते ऑडिशन इत्यर्थम् आगच्छन्ति किम्? ऑडिशन इत्यर्थम् न, बहिः मद्यापणः अस्ति, तेन कारणेन महान् सम्मर्दः अस्ति, ते ऑडिशन इत्यर्थम् न आगच्छन्ति। नमस्कारः। भवतः नाम किम्? मम नाम मुत्तुचामी, अहम् ईरोड नगरतः आगतवान्। अहम् पाचकः। अहम् बहु सम्यक् बहु समीचीनं पायसं पचामि। मया पृष्टं किमर्थं भवान् आगतवान्? अहम् ऑडिशन इत्यर्थम् आगच्छामि। अन्तः गन्तुम् अनुमतिः नास्ति। परन्तु अहम् अन्तः गन्तुम् इच्छामि। भवान् पायसं पातुं जानाति किम्? अहं जानामि, चिन्ता मास्तु। चषकमिदं जलं, चषकमिदं दुग्धं, किञ्चित् शर्करा, किञ्चित् अन्नं, द्राक्षाः, केसरं, एलाचूर्णं चुल्लिकायाः उपरि स्थापयतु। पातयतु। चमसेन पायसं स्वीकरोतु। खादतु। सुगन्धः आगच्छति। इदानीं मम पायसम् आवश्यकम्। पायसम् आवश्यकं किम्? चिन्ता मास्तु, अहं ददामि, स्वीकरोतु। धन्यवादः। अन्तः गच्छतु। अन्तः गच्छामि। इदानीम् अहं पायसं पिबामि। भोजनपेटिकायां तु पायसं नास्ति। भवान् मां वञ्चयति। भवान् तिष्ठतु, तिष्ठतु। धनमपि न प्राप्तवती, पायसमपि न प्राप्तवती। नमस्कारः। अन्तः आगच्छतु। अहं चलनचित्रस्य निर्देशिका अस्मि। भवान् टैटानिक् अवेंजर्स् दृष्टवान् किम्? अहं पश्यामि स्म, परन्तु भवती निर्मितवती वा? अहं तादृशं निर्माणं कर्तुम् इच्छामि, परन्तु मम समीपे धनं नास्ति। परन्तु मम समीपे पायसम् अस्ति, पायसम्। अहं
धनस्य विषये वदामि, भवान् पायसस्य विषये वदति। संवादः कुत्र अस्ति? संवादः मास्तु, किमपि वदतु। किमपि वदतु? ओहो, कृपया कारयानेन विना कारयानं चालयतु। अय्यय्यो, कारयानं विना कारयानं कथं चालयामि? अहं चालयामि। उपविशतु। उपविशामि। गियर स्थापयामि। इंजिन चालयामि। बहिः किं पश्यति भवान्? बहिः सुन्दरा महिला अस्ति। कारयानं चालयतु। बहिः वृष्टिः भवति। वृष्टिः भवति, अहं वाइपर चालयामि। चिक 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 किं जातं भवत्? कार्यानस्य पुरतः एकः शुनकः आगच्छति। शुनकः अस्मि वा? शुनकः? वन्दे मातरम्। सैन फ्रांसिस्को, सैन न न, सैन
ओ अस्तु एतं संवादं स्वीकरोतु पठतु अवगच्छति किम् आम् अवगच्छामि भवान् कः अहं रमेश न संवादे भवान् कः अहम् अर्जुनः अस्तु अहं द्रोणाचार्यः भवान् अर्जुनः अर्जुनः द्रोणाचार्यः गुरु एकः प्रश्नः अर्जुनः पीतवान् किं न किमर्थम् इदानीं पृच्छति पिबति स्म चेत् मम कृतं सुलभमस्ति रमेशाय धनुषं ददातु मद्यं विना मम शरीरं कम्पते चषकः अस्ति किम् परंतु धनमेव स्वीकरोमि धनं ददातु धनं मम दन्तः पतति रक्तं स्रवति निर्देशकः कुत्र अस्ति निर्देशकः अन्तः अस्ति गच्छतु अत्र आगच्छतु किमर्थं धावति भवति अहं मूढः नास्मि अहं बहुचतुरः अस्मि अहं भवती भीता किं मम अभिनयः कथमस्ति एतत् अभिनयः आसीत् किं मूढः
एतत् एक्टिंग नास्ति ओवर एक्टिंग अस्ति क्षम्यतां क्षम्यतां अस्तु अहं चलनचित्रस्य निर्देशिका भवान् टाइटैनिक अवेंजर्स दृष्टवान् किम् अहं न पश्यामि स्म परंतु अहं संस्कृत चलनचित्राणि एव पश्यामि स्म अहमपि तादृश निर्माणं कर्तुम् इच्छामि परंतु मम समीपे धनं नास्ति चिन्ता मास्तु मम समीपे धनं अस्ति अहं धनं ददामि सत्यं भवत्याः कोटिः आवश्यकं अथवा लक्ष आवश्यकं कोटिः कोटिः भवत्याः डॉलर आवश्यकं अथवा रूप्यकाणि आवश्यकं रूप्यकाणि रूप्यकाणि भवत्याः श्वेतरूप्यकाणि आवश्यकं अथवा कृष्णरूप्यकाणि आवश्यकं कृष्णरूप्यकाणि ब्लैक मनी भवत्याः पञ्चशत धनपत्रम आवश्यकं अथवा 2000 धनपत्रम पञ्चशत धनपत्रम मम समीपे पुरातनं पञ्चशत धनपत्रम अस्ति नोटबंदी धनपत्रम आवश्यकं किम् पुरातन पञ्चशत धनपत्रम वामहस्तेन धारयामि अथवा दक्षिणहस्तेन धारयामि अस्तु एतं संवादं स्वीकरोतु पठतु एषः संवादः तु उर्दू भाषायाम् अस्ति उर्दू धन्यवादः अवगच्छति किम् आम् अवगच्छामि अहमपि अभिनयं कर्तुम् इच्छामि भवती अपि अस्तु एतं संवादं स्वीकरोतु धन्यवादः पठतु अवगच्छति किम् आम् अवगच्छामि भवान् कः अहं मुन्ना भाई भवती का अहं सर्किट सम्यक् इदानीं पश्यतु मुन्ना भाई भवन्तं मारयति सर्किट रोदिति मुन्ना भाई चूरिकां क्षिपति सर्किट पतति मुन्ना हसति मुन्ना भाई धावति अवगच्छतः आम् अस्तु इदानीं एक्शन अहं भवतीं मारिष्यामि भवतीं न भवन्तम् ओ सर्किट अस्तु एक्शन रीटेक अहं भवतीं मारिष्यामि रोदिति छुरिकां क्षिपति पतति हसति धावति कथमस्ति मम अभिनयः भवान् भवती मारयति किमर्थं पतति किमर्थं रोदिति भवती किमर्थं हसति किमर्थं धावति बहिः गच्छता गच्छता बहिः क्षम्यतां क्षम्यतां अहं क्रिस्टोफर नोलन इव चलचित्राणि निर्मास्यामि ओपेनहाइमर सदृश चलचित्राणि निर्मास्यामि अहं वैज्ञानिक न्यूटन विषयेण चलचित्रं निर्मास्यामि न आम् अहं वैज्ञानिक भूमित्येतस्य विषये चलचित्रं निर्मास्यामि परंतु ऑडिशन इत्यर्थं तु जनाः न सन्ति किं करणीयम् किं करणीयम् मम भ्राता कार्तिक चंद्रशेखरः एआई डेवलपर अस्ति सः सहायं करिष्यति तम् आह्वयत् अस्तु Thank you.
परंतु किम अहम एआई डेवलपर नास्मि, अहम एआई आर्किटेक्ट अस्मि इति सः उक्तवान्। अस्तु अस्तु, सः रोबोट निर्मास्यति। रोबोट कदा आगमिष्यति? दशघण्टानन्तरम् आगमिष्यति। अस्तु, दशघण्टानन्तरम्। चिट्ठी आगतवान्। चिट्ठीम् आह्वय। अस्तु, चिट्ठी चिट्ठी। चिट्ठी त्वम् उपविश। इदानीं किमपि वद। निन्दा दस्र दस्र। संस्कृतेन वद। मम नाम चिट्ठी। बहु सम्यक्, तं प्रश्नं पृच्छ। अस्तु, अहं सरलमेकं प्रश्नं पृच्छामि, अतिसरलम्। इलेक्ट्रानिक्स् मध्ये ओम्स् लो इति कः निर्मितवान्? लो निर्मितवान्। अवधानेन शृणु, यदि न्यूटन्स् लो न्यूटन् इत्यतेन निर्मितवान्, तर्हि ओम्स् लो कः निर्मितवान्? न्यूटन निर्मितवान्। कथम कथम? लॉ निर्मितवान्। लॉ कथम निर्मितवान्? अस्तु, मन्यस्व त्वं चिट्टी असि। त्वं चिट्टी असि। अहं चिट्टी अस्मि। बहु सम्यक्, त्वं जानासि यत् त्वं चिट्टी असि। बहु सम्यक्। एषा रोटिका अस्ति। एतां रोटिकां त्वं पचसि, तर्हि एतां रोटिकां कः पचति? चिट्टी पचति। बहु सम्यक्, त्वम् अवगच्छसि किम्? इदानीं मन्यस्व त्वम् ओम् असि। एतं लो त्वं निर्मितवान्, तर्हि एतं लो कः निर्मितवान्? एषा रोटिका। ओहो, रोटिका तु उदाहरणार्थम् आसीत् किल। एतं लो त्वं निर्मितवान्, तर्हि एतं लो कः निर्मितवान्? चिट्टी निर्मितवान्। ओ, अहं मम मुखे प्रहृतवती। निश्चयेन चिट्टी निर्मितवान्। भ्राता कार्तिक। कार्तिक चंद्रशेखर एआई डेवलपर नास्ति, एआई आर्किटेक्ट अस्ति। अस्तु अस्तु, त्वं गीतं श्रोतुम् इच्छसि किम्? आम्। इदानीं शृणु। शांति शांति। किमर्थं कंपसि मूढा? मूढा मूढा मूढा। शृणु, किमस्ति किमस्ति? शांति निर्मितवती। शांति का का शांति? अस्तु अस्तु, त्वं कोई मिल गया चलचित्रं दृष्टवान् किम्? आम्। त्वया तु दशवारं दृष्टं स्यात्, मूढा। अस्तु शृणु, ॐ ॐ ॐ ॐ ॐ ॐ ॐ ॐ। बहु सम्यक्, सम्यक् उत्तरं, सम्यक् उत्तरं। ऋतिक् रोशन् निर्मितवान्, जादू निर्मितवान्, प्रीति जिंटा निर्मितवती, क्रेश निर्मितवान्। प्रथमस्य चलनचित्रस्य आरम्भः कदापि न भवेत्। चिन्ता मास्तु, अहं सायं करिष्यामि।